भविष्य पुराणम ब्राह्म पर्व अष्टषष्ट्यधिक शततमोऽध्याय काम प्रदस्त्री कर्तव्य सूर्यव्रत महात्म्य वर्णनम। सुमंतुर्वच एक भक्तेन या नारी कार्तिकं क्षप येन्द्रुप क्षमाहिंसादि नियमैः संयता ब्रह्मचारिणी गुडाज्यं मिश्रं शाल्यन्नं भास्कराय निवेदयेत् पक्षयोरुभयोस्तात् श्रद्धया परायान्विता। पुष्पाणां करवीराणां गुग्गुलं राज्यमादिशेत् सप्तम्यां तातषष्ट्यां वै उपवासरतिर्भवेत्। इन्द्रनीलप्रतिकाशैर्विमानैः सार्वकामिकैः वर्षायुतशतं साग्रं सुरलोके महीयते तथा च सर्वलोकेषु भोगमासाद्य यत्नतः क्रमादागत्य लोकेस्मिन् यथेष्टं विन्दते पतिम्। इत्येवं सर्वयज्ञेषु विधिस्तुल्यप्रकीर्तितः एकभक्तोपवासस्य फलं च सदृशं भवेत्। क्षमा सत्यं दयादानं शौचमिन्द्रियनिग्रहः सूर्यपूजाग्निहवनं सन्तोषस्तेयवर्जनम्। सर्वव्रतेष्वयं धर्मः सामान्यो दशधा स्मृतः। निःशेषम् अहं वक्ष्यामि मासान्मासव्रतं पति। निःशेषम् अहं वक्ष्यामि मासान्मासव्रतं प्रति। मार्गशीर्षे शुभे मासि व्योमपृष्टे विनिर्मितम् गन्धमाल्यैरलङ्कृत्य शुभानन मनोपमम्। ताम्रपात्रादिकैश्चैवाप्यप्सरो गणसेवितैः सुमेरो दशसहस्रे सूर्यलोके महीयते। सर्वदेवकदम्बेषु संप्राप्य विमलां श्रियं क्रमादागत्य लोकेस्मिन् राजानं पतिमाप्नुयात्। पुष्पैरमोमलङ्कृत्य भनवे विनिवेदयेत्। गन्धमाल्यैरलङ्कृत्य शुभानन मनोपमम् ताम्रपात्रादिकांस्यं वा कृत्वा तत्र निवेदयेत्। महापुष्पकयानेन दिव्यगन्धप्रवाहिना सुमेरौ दशसहस्रं सूर्यलोके महीयते। भुक्त्वा तु विपुलान् भोगान् सर्वलोकेषु भारत सम्प्राप्यैत्तं क्रमाल्लोकं यथेष्टं विधते पतिम्। माघे रथम् अश्वयुजं दीपमाल्यविभूषितं पिष्टसानो समायुक्तं कृत्वा यतनमानयेत्। महारथोपमैर्याणैः श्वेताश्वरसंयुतैः वर्षायुतशतं साग्रं
सूर्यलोके महीयते सर्वामराणां लोकेषु प्राप्य भोगान् यतेप्सितान् क्रमादागत्य लोकेऽस्मिन् यथेष्टं पतिमाप्नुयात्। प्रतिमां फाल्गुने मासि कृत्वा पिष्टमयि रवेः गन्धमाल्यैरलङ्कृत्य स्थापयेद्भास्करालये यानैरप्रतिमैर्दिव्यैर्गीतनादसमाकुलैः सुमेरौ दशसहस्रं सूर्यलोके महीयते। सर्वाभिमतलोकेऽस्मिन् प्राप्य भोगान् यतेप्सितान् पुनरित्य इमं लोकं यथेष्टं विन्दते पतिं कृत्वा ऋणं तथा चैत्रे गन्धमाल्योपशोभितं स्थाप्य पात्रे यथोक्ते तो भास्कराय निवेदयेत्। शरदिन्दुप्रतिकाशैर्विमानैः सार्वकामिकैः वर्षायुतशतं साग्रं सूर्यलोके महीयते। कर्मक्षयादिहागत्य पुत्रपौत्रसमन्वितम् अभीष्टं पतिमासाद्य लभेद्भोगान् सुदुर्लभान्। तण्डुलाढकपिष्टेन कृत्वा वै मेरुपर्वतं निक्षुभार्कसमायुक्तं सर्वधातुविभूषितम् नानालङ्कारसम्पन्नं नानामाल्यविभूषितं सर्वरत्नसमायुक्तं स्थापयेद्भास्करालये। महद्व्योमव्रतं येत्तत् वैशाख्येय समाचरेत् नानाविधैश्च यानैस्तु सूर्यलोके महीयते। सौरादि सर्वलोकेषु भुक्त्वा भोगान् अशेषतः क्रमादागत्य लोकेऽस्मिन् राजानं पतिमाप्नुयात्। द्वितीयं च तथा पद्मं आषाढे पिष्टमुत्तमं सर्वबीजरसैपूर्णं कृत्वा तु शुभ्रलक्षणं नानाकेशरगन्धाढ्यं सर्वरत्नविभूषितम्। एतैर्वा हैमभिर्याणैः सर्वभोगान् वितैर्नृप वर्षकोटिशतं साग्रं सूर्यलोके महीयते। भुक्त्वा तो विपुलान् भोगान् सर्वलोकेष्वनुक्रमात् प्राप्ता तु सर्वभोगाढ्यं तरुणं विन्दते पतिं सर्वधातो समाकीर्णं विचित्रध्वजशोभितम् निवेदयेत् सूर्याय श्रावणे तिलपर्वतम्। स्वच्छन्दगामिभिर्याणैर्नानावर्णविभूषितैः वर्षकोटिशतं साग्रं सूर्यलोके महीयते। सम्प्राप्य विविधान् भोगान् बह्वाश्चर्यसमन्वितान् क्रमान् लोकम् इमं प्राप्य राजानं विन्दते पतिं कृत्वा भाद्रपदे मासि व्योमशालीमयं नृप वितानध्वजच्छत्राढ्यं नानामालाविभूषितम् तरुणार्ककरप्रख्यैर्मायाणैः सुशोभनैः
वर्षकोटि सहस्राणि सूर्यलोके महीयते। संप्राप्य विविधान भोगान् सर्वान् निमेष संभवान् क्रमादागत्य लोकेस्मिन् राजानं विन्दते पतिम्। कृत्वा चाश्व युजेमासी विपुलं धान्य पर्वतम् सुवर्णवस्त्रगन्धाढ्यं भास्कराय निवेदयेत्। सावित्रैश्च महायानैर्वरभोगसमन्वितैः वर्षकोटिसहस्राणि सूर्यलोके महीयते। सूर्यलोकादिलोकेषु भुक्त्वा भोगान् इतीप्सितान् अस्मिन् लोके च संप्राप्ता राजानं विन्दते पतिम्। चन्द्राग्निभास्कराणां तु कान्तितेजप्रभान्वितम्। यं यं कामं समुद्दिश्य नरनारी नपुंसकाः पूजयन्ति रविं भक्त्या तत्सर्वं प्राप्नुवन्ति। पूजयन्ति रविं भक्त्या तत्सर्वं प्राप्नुवन्ति। इति श्री भविष्य महापुराणे ब्राह्मे पर्वणि सप्तमी कल्पे सौरधर्मेषु कामप्रदस्त्रीव्रतवर्णनं नामाष्टषष्ट्युत्तरशततमोऽध्यायः।